इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहु क्षेत्रज्ञा इति तद्वितः सायरम् उत्तरे दात्मानात्मानं नात्मान मनसादेत् आत्मैव ह्यात्मवो बन्धु आत्मैव रिपुरात्मनः सायरम् सायरम् सत्वं रजस्तम इति गुणाः प्रकृति संभवाः निबभ्नन्ति महाभावो देहे देहि नम व्ययम् सरम् सायरम् अद्वेष्टा सर्वभूतानां मैत्र करुणैव च निर्ममो निरहंकारा समदुःख सुखक्षमी सायरम् अनुद्वेगकरं वाक्यं सत्यं प्रियहितं चयत् स्वाभ्यायाव्यसनं चैव वाग्मयं तप उच्यते सायरम्।